मेधा सूक्तम् ॐ यश्चन्दसामृषभो विश्वरूपः छन्दोभ्योऽद्यमृता आत्सं समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णा आभ्यां भूरिविश्रुवं ब्रह्मणकोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः शान्ति ॐ मेधा देवी जुषमाणा न आगा आदिश्वाजीभद्रासुमनस्य माना त्वया जुष्टानुदमाना दुरुक्ता आन् बृहद्वदेमविदधे सुवीरा त्वया जुष्टसृशिर्भवदि देवी त्वया ब्रह्मा गदश्रीरुद त्वया आ त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां म इन्द्रो ददातु मेधां देवी सरस्वती मेधा मे अश्विना वुवा पुष्करस्रजा अ॒प्सरासु मेधा गन्धर्वेषु च यन्मनः देवी मेधा सरस्वती सा मा स्वाहा आमां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगदी जगम्या पयसा पिन्नमाना सा मां मेधा सुप्रतीकाजुषन्दाम् मयि मेधां मयि प्रजामयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजामयीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु ॐ हंसहंसाय हमसा विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयाद ॐ शान्ति शान्ति शान्तिः